ನಮ್ಮ ಎಲ್ಲ ಅಭಿಲಾಷೆಗಳನ್ನೂ ಬೇಡಿಕೆಗಳನ್ನು ಈಡೇರಿಸಿಕೊಡುವ ಕಲಿಯುಗ ಕಾಮಧೇನು ಎಂದೆನಿಸಿರುವ ಗುರು ಸಾರ್ವಭೌಮ ಸದ್ಗುರು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಪುಣ್ಯಾಷ್ಟೋತ್ತರ ಪಠಿಸುತ್ತಾ ಪೂಜಿಸೋಣ श्रीराघवेन्द्राय नमः ॐ सकलप्रदात्रे नमः ॐ नमः ॐ क्षमासुरेन्द्राय नमः ओम् हरिपादकञ्जनिषेवणालब्धसमस्तसम्पदे नमः ॐ देवस्वभावाय नमः ॐ द्विविजद्रुमाय नमः ओम् इष्टप्रदात्रे नमः ॐ भवस्वरूपाय नमः दुःखदूलसङ्घाग्निचर्याय नमः ॐ सुखधैर्यशालिने नमः ॐ समस्तदुष्टग्रहनिग्रहेशाय नमःपप्लवसिन्धुसेतवे नमः ओम् निरस्तदोषा जनमः ओम् निरवद्यवेषा जनमः ओम् प्रत्यर्थिमोकत्वनिदानभाषा जनमद्वत्परिज्ञेयमहाविशेषा ओम जनमः ओम् वाग्वैखरी निर्जितभव्यशेषा जनमः ओम् सन्तानसम्वत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाठवादिदात्रे नमः ॐ समस्त दोषहन्त्रे नमः ॐ श्रीगुरुराघवेन्द्राय नमः ॐ तिरस्कृतसुरनयीजलपादोदकमहिमपते नमः ॐ ओम् नाशनाय नमः ॐ महावन्द्यासुपुत्रप्रदाय नमः ॐ व्यङ्गस्वङ्गसमृद्धिदाय नमः ॐ ग्रहमहापापहाय नमः

स्वान्दभेदचिह्नादराय नमः ओम् सर्वविद्याप्रवीणाय नमः ओम् अपरोक्षिकृतश्रेशाय नमः ॐ समुपेक्षिकृतभावजाय नमः ओम् अपेक्षितप्रदात्रे नमः ओम् दया दाक्षिण्यवैराग्यवाक्ताटवमुखाङ्किताम् शापानुग्रहशक्ताय नमः ओम् अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयादितोषनाशकाय नमः ओम् अष्टाक्षरजपेष्टार्थप्रदात्रे नमः त्मात्मीयसमुद्भवकायज दोषहन्त्रे नमः ओम् सर्वपुमर्थप्रदात्रे नमः ओम् कालत्रयप्रार्थनकर्तैः कामुष्क सर्वेष्ठप्रदात्रे नमः ओम् अगम्यमहिम्ने नमः ओम् महायशसे नमः ॐ श्रीमद्धमदुग्धाब्धिचन्द्राय नमः य नमः ॐ यथाशक्तिप्रदक्षिणकर्त्रे सर्वयात्राफलदात्रे नमः ॐ शिरोधारण स्ववृन्दावनगतजलाय नमः ॐ सर्वाभीष्टदात्रे नमः ॐ सङ्गीर्तनेन वेदाध्यर्थज्ञानदात्रे नमः संसारोद्धारकर्त्रे नमः ॐ कुष्ठादिरोगनिवर्तकाय नमः न्धदिव्यदृष्टिदात्रे नमः ॐ वेणमोगवार्थदित्वप्रदात्रे नमः ओम् प्रदात्रे नमः ओम् पूर्णसम्पत्तिदात्रे नमः ॐ कुक्षिगतसर्वदोषघ्न ओं पङ्गुखञ्जसमीचीनावयवदात्रे नमः दिव्यज्ञानभक्त्यादिवर्धनाय नमः सर्वाभीष्टदाय नमः राजचोरमहाव्याघ्रसर्पनक्रादिपीडाघ्रे and i

मुेन्द्रवध्यपादाब्दाय नमः ओं क्षमासुरगणाधीशाय नमः तत्त्वप्रदर्शकाय नमः ॐ इष्टप्रधानकल्पद्रुमाय नमः ॐ श्रुत्यर्थबोधकाय नमः भव्यकृते नमः ॐ बहुवादिविजयिने नमः गुणवर्धन पादाभ्याम अभिषेक जल संदयाय नमः ॐ द्युनदी बल्य सद्गुणाय नमः ॐ भक्ता गृद्धं सगर निज मूर्ते प्रदर्शकाय नमः ॐ जगतगुरुवे नमः ॐ कृपा निभये नमः ॐ सर्वशास्त्र विचारदाय नमः ॐ निखिल इंद्रिय

कृते नमः ॐ व्याख्यानकृताचार्याय नमः ॐ मन्त्रालयनिवासिरे नमः ॐ न्यायमुक्तावलीकर्त्रे नमः ॐ चन्द्रिकाव्याख्याकर्त्रे नमः ॐ स्वतन्त्रदीपिकाकर्त्रे नमः गीतार्थसङ्ग्रहकृते